येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयम् अणञौ च इति सूत्रपर्यन्तं वयं दृष्टवन्तः। सत्यं न? तावत्पर्यन्तम् अभवत् अणञौ। तत्र जातः इत्यर्थे अग्रिमं सूत्रं श्रविष्ठा फाल्गुन्यनुराधा स्वाति तिष्य पुनर्वसु हस्त विशाख आषाढा बहुलात् लुक् इति सूत्रमस्ति। तत्र श्रविष्ठा फाल्गुन्य अनुराधा स्वाति तिष्य पुनर्वसु हस्त विशाखा आषाढ़ बहुलात् लुक् इति। तत्र एते सर्वे नक्षत्रवाचकाः शब्दाः सन्ति। के तत्र एवमस्ति श्रविष्ठा फाल्गुनी अनुराधा स्वाति तिष्य पुनर्वसु हस्त विशाखा आषाढ़ा बहुला एतेभ्यः इति अर्थः। लुक् विधायकं सूत्रं लुक् लोपः विधीयते। लुक् लोप विधायकं सूत्रमेतत्। लुक् लोपः विधीयते अनेन सूत्रेण। कस्य लुक् लोपः विधीयते इत्युक्ते तत्र जातार्थप्रत्ययस्य लुक् लोपः विधीयते इत्यर्थः। जातार्थप्रत्ययस्य लुक् लोपः विधीयते। तत्र पश्यतु किं किम् अनुवृत्तिः अस्ति इति एकवारं पश्यामः। तत्र जातः इति अनुवर्तते। अत्र तत्र जातः इति अत्र अनुवृत्तिः अस्ति। तदनन्तरं पुनः शेषे इति अधिकारः तद्धिताः। तदनन्तरं ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। एते सर्वे तत्र यथावत् पूर्वप्रकारेण अत्र भवति इत्यर्थः। तर्हि एतेभ्यः नक्षत्रवाचकेभ्यः शब्देभ्यः किं भवति? जातार्थप्रत्ययस्य तत्र जातः इत्यर्थे यः तद्धितप्रत्ययः भवति तस्य तद्धितप्रत्ययस्य किं भवति? लुक् लोपः भवति इत्यर्थः। तेभ्यः नक्षत्रवाचिभ्यः परस्य जातार्थप्रत्ययस्य लुक् लोपः स्यात् इति सूत्रार्थः। तर्हि तत्र लुक् लोपः भवति। तदनन्तरम् अपरमपि कश्चन नियमः अस्ति। तद् एतेन सह अनुबन्धनियमः। तद् अनुबन्धनियममपि वयं पठित्वा तदनन्तरम् एतस्य उदाहरणं प्रति गच्छामः। तर्हि अनुबन्धनियमः नाम तत् पश्यतु। इदानीं वयं गच्छामः प्रथमाध्यायस्य द्वितीयपादस्य सूत्रमस्ति लुक् तद्धित लुकि इति। अस्माकं प्रकरणं चलति चतुर्थाध्याये तृतीयपादे। इदानीम् एतदेकं विशिष्टं तत्र रूपसिद्धिनिमित्तम् आचार्यः अत्र प्रथमपादस्य एकं सूत्रम् उक्तवान्। प्रथमाध्यायस्य द्वितीयपादस्य लुक् तद्धित लुकि इति। तद्धित लुकि यत्र तद्धितप्रत्ययस्य लुक् लोपः भवति। तद्धित लुकि लुक् तद्धित लुकि इति द्विपदं सूत्रम्। लुक् तद्धित लुकि इति द्विपदं सूत्रम्। प्रथमस्य द्वितीये इदं सूत्रम् इति मनोरमा।
प्रथमस्य द्वितीये इदं सूत्रम् इत्युक्ते प्रथमाध्यायस्य द्वितीयपादे इदं सूत्रम् इत्यर्थः। उपसर्जन स्त्री प्रत्ययस्य इत्यर्थः। उपसर्जन स्त्री प्रत्ययस्य इति तत्र अनुवृत्ति अस्ति। गोस्त्रियोरुपसर्जनस्य इति सूत्रात् गोस्त्रियोरुपसर्जनस्य इति सूत्रं भवन्तः स्मरन्ति। गोस्त्रियोरुपसर्जनस्य इति सूत्रात् किम् अनुवर्तते अत्र? स्त्री इति अनुवर्तते, उपसर्जनस्य इति अनुवर्तते। स्त्री इति अनुवर्तते, अनन्तरम् उपसर्जनस्य इति च अनुवर्तते। तर्हि तत्र किं भवति इति पश्यामः। तत्र सूत्रार्थः कथं भवति इति पश्यामः। तत्र एकवारं पश्यतु। उपसर्जन स्त्री प्रत्ययस्य इति गोस्त्रियोरुपसर्जनस्य इत्यतः तदनुवृत्तेरिति भावः। तर्हि सूत्रार्थं पश्यामः इदानीं। तद्धितलुकि सति उपसर्जन स्त्री प्रत्ययस्य लुक् स्यात् इत्यर्थः। उपसर्जनम् इत्युक्ते अत्र अप्रधानम् इत्यर्थे युज्यते। अप्रधानः इत्यर्थे उपसर्जन शब्दः अत्र प्रयुक्तः। भवन्तः जानन्ति सप्योपसर्जन इत्यादि प्रयोगेषु उपसर्जनत्वं नाम अप्रधानं भवति। यत्र यत्र प्रातिपदिकम् अप्रधानं भवति, अन्यम् अर्थं योजयति दर्शयति, तत्र उपसर्जनत्वं भवति। यदा वयं जानीमः बहुव्रीहि समासेषु सामान्यतः उपसर्जनत्वं भवति। बहुव्रीहि समासेषु शब्दानाम् उपसर्जनत्वं भवति। किमर्थं? तत्र तृतीयमर्थम् अर्थात् पूर्वपद उत्तरपदात् भिन्नं कमपि अर्थं दर्शयति इति कृत्वा तत्र सामान्यतः बहुव्रीहि समासे ये प्रातिपदिकानि यानि प्रातिपदिकानि भवन्ति तानि उपसर्जनानि भवन्ति, अप्रधानानि भवन्ति, अथवा उपसर्जनम् इत्युक्ते गौणाः भवन्ति इत्यर्थः। प्रातिपदिकार्थः गौणः भवति। तर्हि तद्धितलुकि यत्र तद्धितप्रत्ययस्य लुक् लोपः भवति, यत्र तद्धितप्रत्ययस्य लुक् लोपः भवति, तत्र तद्धितलुकि सति किं भवति? उपसर्जन स्त्री प्रत्ययस्य लुक् स्यात्। उपसर्जन स्त्री प्रत्ययस्य लुक् स्यात्। यत्र उपसर्जन स्त्री प्रत्ययः अपि भवति। यदा श्रविष्ठा, फाल्गुनी, चित्रा, रे इत्यादि भिन्न भिन्न ये नक्षत्रवाचक शब्दाः अत्र उक्ताः पूर्वं, ते सामान्यतः सर्वे शब्दाः स्त्रीवाचकाः भवन्ति। सामान्यतः नक्षत्राणि सामान्यतः सर्व नक्षत्रवाचक नक्षत्राणि स्त्रीलिङ्गे भवन्ति। स्त्रियः नक्षत्राणि भवन्ति वा इति अहं न जानामि, परन्तु नक्षत्राणि तु स्त्रियः भवन्ति इति जानामि। तत्र सर्व नक्षत्रवाचक शब्दाः अपि एवं भवन्ति। श्रविष्ठा, फाल्गुनी, अनुराधा, स्वाति, तिष्य सर्वम् एवमेव भवति। स्त्रीलिङ्गशब्दाः भवन्ति। तर्हि अन्वयः अस्ति। सर्वाणि नक्षत्राणि स्त्रीवाचकानि भवन्ति इति। तस्य व्यतिरेकः भवति वा इति अहं न जानामि। सर्वाः स्त्रियः नक्षत्राणि भवन्ति वा? अन्वयः अस्ति, व्यतिरेकः अहं न जानामि। तर्हि तत्र पश्यतु, वयं पश्यामः अत्र किमस्ति अत्र? श्रविष्ठासु जातः, श्रविष्ठासु जातः इति श्रविष्ठः। श्रविष्ठासु जातः इति श्रविष्ठः इति नक्षत्रवाचकशब्दः। तत्र श्रविष्ठः इति बहुवचन प्रयोगः भवति। तत्र नक्षत्राणां समूहः भवति इति कृत्वा वयं पठितवन्तः। तत्र सन्धिवेलादि ऋतु नक्षत्रेभ्यो अण् इति सूत्रं वयं द्वित्रिदिनेभ्यः पूर्वं पठितवन्तः। सन्धिवेलादि ऋतु नक्षत्रेभ्यो अण् इति सूत्रेण तत्र अण् प्रत्ययः भवति। तर्हि कथं प्रक्रिया भवति? श्रविष्ठा इति शब्दः, श्रविष्ठा इति शब्दात् अण् प्रत्ययः, श्रविष्ठा अण्ण नकारस्य लोपः, श्रविष्ठा अ। अनेन सूत्रेण, केन सूत्रेण? तत्र श्रविष्ठा, फाल्गुन्य, अनुराधा, स्वाति, तिष्य, पुनर्वसु, हस्त, विशाखाषाढ, बहुलाद्लुक् इति सूत्रेण तत्र जातार्थे यः तद्धित प्रत्ययः अस्ति अण् इति, तस्य अण् प्रत्ययस्य लुक् लोपः भवति। तर्हि श्रविष्ठा अण् इत्यतः अण् इत्यस्य लोपः भवति।
अण् इत्यस्य लोपः भवति। अण् इत्यस्य लोपः भवति चेत् तत्र किं भवति? श्रविष्ठा इति भवति। श्रविष्ठा इति भवति। श्रविष्ठा इत्यत्र पश्यतु भवन्तः, श्रविष्ठा इति स्त्रीवाचकः शब्दः, तत्र टाप् प्रत्ययः अस्ति। श्रविष्ठा शब्दे टाप् प्रत्ययः अस्ति। श्रविष्ठा इति अस्ति खलु, दीर्घः अस्ति, तर्हि स्त्रीलिङ्गशब्दः, तत्र कः प्रत्ययः अस्ति? टाप् प्रत्ययः अस्ति। श्रविष्ठा, श्रविष्ठा टाप् इति अस्ति। तर्हि तस्य टाप् प्रत्ययस्य किं भवति? इदानीं तद्धिद लुक् अभवत् अत्र पूर्वसूत्रेण। तद्धिद प्रत्ययस्य लुक् लोपः जातः, अण् प्रत्ययस्य लुक् लोपः जातः। तर्हि लुक् लोपः जातः इति कृत्वा अत्र किं भवति? अत्र अनेन सूत्रेण, केन सूत्रेण? इदानीं लुक् तद्धिद लुकि इति द्वितीयं सूत्रं वयं पठितवन्तः। तत्र लुक् तद्धिद लुकि इति सूत्रेण तत्र किं भवति? तत्र तस्य टाप् प्रत्ययस्य लोपः भवति। कारण तत्र वस्तुतः तत्र श्रविष्ठा इति विषयः अस्माकं मुख्यं नास्ति, गौणः अस्ति, तत्र उपसर्जनम् अस्ति। तद् किमर्थं? तत्र जातः इत्यर्थे अस्माकं लक्ष्यमस्ति खलु, श्रविष्ठा इति नास्ति। श्रविष्ठा नक्षत्रे जातः इति अस्ति। तर्हि श्रविष्ठा नक्षत्रे जातः इति विवक्षा भवति, तर्हि श्रविष्ठा इति स्त्रीलिङ्गत्वं तत्र वस्तुतः गौणमस्ति, तस्य मुख्यता नास्ति, गौणः अस्ति। तर्हि गौणः अस्ति इति कृत्वा उपसर्जनमस्ति। तत्र उपसर्जनस्य टाप् प्रत्ययस्य तत्र लुक् लोपः भवति। लुक् लोपः भवति चेत् तत्र किं भवति? तत्र लुक् लोपे सति श्रविष्ठ इति ह्रस्वः भवति। श्रविष्ठ टाप् प्रत्यये निर्गते श्रविष्ठ इति भवति। श्रविष्ठ, तर्हि किं रूपं भवति? श्रविष्ठः इति भवति रूपं। पश्यतु कथं भवति। तत्र श्रविष्ठ, श्रविष्ठासु जातः इत्यर्थे पश्यतु ऋतु अणः इति मनोरमां पश्यतु। ऋतु अणः इति सन्धिवेलादि ऋतु नक्षत्रेभ्यो अण् इति सूत्रेण अण् तस्य लुकि स्त्री प्रत्ययस्य निवृत्ति। लुक् तद्धिद लुकि इत्यत्र अप्रधानमेव उपसर्जनम् इत्यर्थः। तत्र तु उपसर्जन संज्ञा तद् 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 समास प्रकरणे वयम् उपसर्जन संज्ञा पठामः। उपसर्जनं पूर्वम् इत्यत्र तत्र किं सूत्रमस्ति? प्रथमानिर्दिष्टं समासः। किमिति? प्रथमानिर्दिष्टं समासः उपसर्जनम्। प्रथमानिर्दिष्टं समासः उपसर्जनम् इति अस्ति खलु, तदुपसर्जनं नास्ति। अत्र प्रथमानिर्दिष्टं समासः उपसर्जनम् इति नास्ति, अत्र अप्रधानम् इत्यर्थे उपसर्जनम् इत्यर्थः। तत्र न तु शास्त्रीयम् इति, न तु शास्त्रीयं, शास्त्रीयम् उपसर्जनं नास्ति अत्र, अशास्त्रीयम् उपसर्जनम् अत्र नास्ति इत्यर्थः। असम्भवाद् इत्यर्थः, तत्तु सम्भवः एव नास्ति, अस्मिन् प्रकरणे तत्तु सम्भवः एव नास्ति इत्यर्थः। रैट्? तर्हि किं भवति? श्रविष्ठ इति शब्दः भवति। श्रविष्ठ इत्युक्ते श्रविष्ठा नक्षत्रे जातः इत्यर्थे कः शब्दः? श्रविष्ठः इति शब्दः। श्रविष्ठः इति शब्दः भवति। एवमेवम् अन्ये शब्दाः अपि द्रष्टव्याः। यदा यदा उदाहरणम् अग्रिमं किमस्ति? फाल्गुनः इति अस्ति। फाल्गुनः इति एकं पुनः पश्यामः। फाल्गुनः इत्यस्य किं भवति? फाल्गुनी इति नक्षत्रवाची शब्दः। फाल्गुनी, फाल्गुनी नक्षत्रे जातः, फाल्गुनी नक्षत्रे जातः इत्यर्थे तत्रापि एवमेव भवति। फाल्गुनी अण् भवति, अण् प्रत्ययस्य लुक् लोपः भवति। तत् लुक् तद्धिद लुकि इति तत्र फाल्गुनी इत्यत्र ङीप् अस्ति। फाल्गुनी इत्यत्र ङीप् अस्ति, तद्धिद प्रत्ययः ङीप्, क्षम्यतां स्त्री प्रत्ययः ङीप्, तस्य स्त्री प्रत्ययस्य ङीपः लोपः भवति। तर्हि किं रूपं भवति? फाल्गुनी शब्दात् ई निर्गच्छति, तर्हि फाल्गुन इति भवति। फाल्गुन, तर्हि फाल्गुनः, फाल्गुन्यः जातः इति, फाल्गुन्योः जातः इति। फाल्गुन्योः जातः इति प्रयोगः अस्ति इति अत्र मनोरमायां। फाल्गुनी नक्षत्र द्वन्द्ववाची स्यात् कदाचित्, परन्तु अस्माकं पुस्तकेषु फाल्गुन्यां जातः इति एकवचने अस्ति प्रयोगः।
कुत्रचित् नक्षत्राणां समूहः भवति यदा श्रविष्ठा इति समूहः अस्ति तेन कारणेन तस्य सर्वदा नित्य बहुवचनं भवति तस्य प्रयोगः एवं सन्ति पुनः अनुराधा नक्षत्रमस्ति अनुराधा नक्षत्रे जातः अनुराधः इत्युक्ते अनुराधा नक्षत्रे जातः इति अनुराधः पुनः किमस्ति अग्रे स्वातिः स्वात्यां जातः इत्यर्थे स्वातिः पुष्य नक्षत्रे जातः इति तिष्यम् इति पुष्यं समानं तिष्ये जातः इति किमस्ति तिष्यः पुनर्वसुः जातः इति पुनर्वसुः हस्ते जातः इति हस्तः विशाखा इति नक्षत्रद्वन्द्वमस्ति विशाखयोः जातः हस्ते जातः हस्तः एतत् सर्वं मनोरमायाम् अस्ति विशाखयोः जातः विशाखः आषाढः इति बहुवचनान्त नक्षत्रसमूहः अस्ति आषाढासु जातः आषाढः बहुला नक्षत्रं बहुवचनान्तमस्ति बहुलासु जातः बहुलः इति एवम् अन्यानि रूपाणि भवन्ति पूर्वोक्तप्रकारेण लुक्लोपः तद्धितलुक् इति द्वयं भवति तत्र एवं तत्र रूपाणि भवन्ति इति एतस्य आशयः तत्र कानिचन वार्तिकानि सन्ति एतस्मिन् सन्दर्भे तद् वयं पश्यामः इदानीं पश्यतु तत्र श्रमिष्ठासु जातः अत्र द्वित्रि वार्तिकानि सन्ति एतस्मिन् सूत्रे चित्रा रेवती रोहिणीभ्यः स्त्रियाम् उपसंख्यानम् तत्र आचार्यः पूर्वोक्त 7-8 नक्षत्राणां विवरणं दत्तवान् परन्तु वार्तिककारः तेन सह लुक्लोपस्य गणे इतोपि नक्षत्रत्रयं योजयति किं चित्रा रेवती रोहिणी इति तत्र किं करोति तत्र चित्रा रेवती रोहिणीभ्यः स्त्रियाम् उपसंख्यानम् इति तत्र योजयति किं भवति तत्र वार्तिकं पश्यामः रेवती तत्र किं भवति चित्रादिभ्यः परस्य स्त्रीरूप जादार्थक प्रत्ययस्य लुक् इत्यर्थः इति पूर्वोक्तप्रकारेण वार्तिकस्य अर्थः मनोरमायां दत्तः अस्ति मनोरमां पश्यतु चित्रादिभ्यः इत्युक्ते एतानि त्रीणि चित्रा रेवती रोहिणी इति नक्षत्रत्रयं चित्रा रेवती रोहिणी इति एतेभ्यः चित्रादिभ्यः परस्य स्त्रीरूपजादार्थक प्रत्ययस्य इति उभयस्यापि तत्र स्त्रीरूपप्रत्ययस्य अनन्तरं जादार्थकप्रत्ययस्य इति स्त्रीरूपजादार्थकप्रत्ययस्य किं भवति दश एतयोः तत्र जादाद्यर्थे विहितप्रत्ययस्य स्त्रीलिङ्गे जादाद्यर्थ विहितस्य एतस्य लुक् प्रत्ययस्य किं भवति जादार्थक प्रत्ययस्य लुक् लोपः भवति लुक् इत्यर्थः पूर्वोक्तप्रकारेण इव सर्वनियमाः पूर्वोक्तप्रकारेण इव यथा सूत्रे प्रतिपादितं तदैव भवति अत्रापि लुक् लोपः भवति इत्यर्थः तर्हि तत्र किं भवति उदाहरणं किमस्ति पश्यतु अत्र चित्राशब्दात् पश्यतु चित्रायां जाता इति अस्ति चित्रायां जाता इत्यर्थे स्त्रीलिङ्गे अस्ति चित्रायां जाता इत्यर्थे चित्रा नक्षत्रात् अण् प्रत्ययः भवति अण् प्रत्ययस्य पुनः लुक् लोपः भवति अण् प्रत्ययस्य लुक् लोपः भूत्वा तत्र किं भवति पुनः तत्र किं भवति तत्र वस्तुतः लुक् तद्धितलुकि इति तत्र लुक् तद्धितलुकि इति सूत्रेण लुक् लोपः भवति चेदपि
पुनः स्त्रीप्रत्ययः तु भवत्येव। किमर्थं भवति? कारणं तत्र अस्माकं विग्रहवाक्यं तु स्त्रीलिङ्गे निर्दिष्टमस्ति। चित्रायां जाता अस्ति, चित्रायां जातः अस्ति चेत् चित्रः भवति। यदा चित्रायां जाता इति स्त्रीलिङ्गे अस्ति इति कृत्वा पुनः टाप् प्रत्ययः भवति, चित्रा इति भवति। सो चित्रा अण्, अनेन वार्तिकेन अण् प्रत्ययस्य लुक् लोपः, लुक् तद्धित लुकि इति सूत्रेण टाप् लोपः, चित्र इति भवति। परन्तु जातार्थे पुनः किं भवति? पुनः टाप् प्रत्ययः, जाता इत्यर्थे टाप् प्रत्ययः स्त्रीत्वविवक्षायां। कारणम् अस्माकं विषयः स्त्रीलिङ्गे अस्ति, चित्रायां जाता स्त्री अस्ति। इदानीं पूर्वं फाल्गुन्यां जातः पुरुषः आसीत्, अत्र स्त्री अस्ति इति कृत्वा पुनः किं भवति? टाप् प्रत्ययः भवति। टाप् प्रत्ययः भूत्वा तत्र किं भवति? चित्रा इति रूपं भवति। टाप् प्रत्यये चित्रा इति रूपं भवति। सुप्रत्यये सुप्रत्ययस्य लोपे टाप् चित्रा इति भवति। हा पश्यतु, तत्र रेवती रोहिणी आभ्यां किं भवति? लुक् तद्धित लुकि इति लुकि कृते पिप्पल्यादेः आकृतिगणत्वात् पुनः ङीष् भवति। तत्रापि एवमेवं भवति। रेवती अनन्तरं रोहिणी इति नक्षत्रद्वयम् आभ्यां तत्र किं भवति? लुक् तद्धित लुकि इति सूत्रेण लुक् भवति। लुक् भवति चेदपि तत्र किं भवति इति वदति, पिप्पल्यादेः इति। तत्र पिप्पली आदि आकृतिगणः अस्ति, तत्र गणपठितशब्दः इति कृत्वा पुनः तत्र ङीष् प्रत्ययः भवति इति अस्ति तत्र। तस्मात् रेवती रोहिणीभ्यां, रेवती शब्दः रेवत्यां जाता, रोहिण्यां जाता इति। तत्र एतेषु त्रिषु चित्रा मध्ये टाप्, रेवती अनन्तरं रोहिणी मध्ये किं भवति? तत्र ङीप् च, लुकद्धित लुकि इति सूत्रेण लोपे जाते टाप् तथा पिप्पल्यादि आकृतिगण पठित शब्देन ङीष् इति पुनः प्रत्ययः भवति इत्यर्थः। तत्र सर्वं स्त्रीत्व विवक्षायाम् अस्ति। रेवत्यां जाता अस्ति, रोहिण्यां जाता अस्ति, जातः अस्ति चेत् न भवति, जाता अस्ति। जाता अस्ति इति कृत्वा चित्रा शब्दात् टाप् प्रत्ययः भवति, रेवती रोहिणी शब्दात् ङीष् प्रत्ययः भवति। तर्हि रेवती इति अनन्तरं रोहिणी इति। सामान्यतः रेवती रोहिणी इत्यादि नामानि महिलायाः एव स्थापयति, पुरुषाणां न स्थापयति। रेवत्यां जातः इति कृत्वा रेवतः इति सामान्यतः प्रयोगः न दृश्यते। रेवत्यां जातः इति अर्थे रेवती इति प्रयोगः करोति। रोहिणी इति नाम अस्ति स्त्रीणां, चित्रा इति नाम अस्ति, फाल्गुनी इति नाम अस्ति। एतानि नामानि पुरुषवाचक न जानामि तत्सर्वं कथम् इति। एतत् सर्वं यदा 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 कानिचन नक्षत्राणि पुल्लिङ्गेपि सन्ति, यदा हस्तः इति हस्तः हस्ता इति, परन्तु एतानि नामानि सामान्यतः पुरुषाणां न दृश्यते। सामान्यतः मम स्मरणे तु तथा न दृश्यते। नक्षत्रवाचकशब्दाः पुरुषनामानि इति कुत्रचित् पुत्रः वगैरे न जानामि अहं, तथा न दृश्यते। सामान्यतः महिलानामानि भवन्ति, चित्रा रेवती रोहिणी फाल्गुनी इत्यादि, अश्वती अश्विनी इत्यादि। अस्तु, अग्रिममेकं वार्तिकं फल्गुन्याषाढाभ्यां तानौ वक्तव्यौ इति। तत्र एकः विशिष्टनियमः, अपवादप्रत्ययः। अत्र अपवादप्रत्ययः फल्गुन्याषाढाभ्यां तानौ वक्तव्यौ इति। फल्गुन्याषाढाभ्यां किं करणीयं? तानौ वक्तव्यौ इति। तानौ इत्युक्ते प्रत्ययद्वयम्। तानौ इति प्रत्ययद्वयमस्ति तत्र। टा इति अनन्तरं किमस्ति? तत्र टा इति प्रत्ययः, अन इति प्रत्ययः। तत्र फाल्गुनी नक्षत्रं तथा आषाढ, फाल्गुनी अनन्तरम् आषाढ, ततः जातादर्थे किं भवति?
अण् प्रत्ययस्य अपवादरूपेण तत्र टप् प्रत्ययः भवति फाल्गुनी शब्दात् अनन्तरं पुनः आषाढ शब्दात् अन् प्रत्ययः भवति इत्यर्थः तत्र जातः इत्यर्थे किमस्ति किं किं तत्र मनोरमायां सूत्रार्थः दत्तः स्यात् भवन्तः द्रष्टुं शक्नुवन्ति आषाढः अस्ति वा आषाढः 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 किं मुद्रितमस्ति भवतां पुस्तके मुद्रणदोषः अस्ति वा फल्गुन्याषाढाभ्याम् इति आवश्यकम् आषाढ इति नास्ति खलु आषाढ इत्येव अस्ति आषाढ इति दृश्यते आषाढ इत्येव दृश्यते परन्तु आषाढ इत्येव प्रचलितं रूपमस्ति अस्तु अस्तु अत्र यथा अस्ति तथा स्वीकुर्मः फल्गुनी आषाढ इति मम मनसि पूर्वमेव आषाढ इति शब्दः अस्ति तेन कारणेन यदा अहं स्पेल्लिङ्ग् न दृष्टवान् व्यवहारे आषाढ इति वक्तव्यं सत्यं सत्यं न भवति भो एतादृशप्रयोगेषु भेदः भवति कुत्रचित् आषाढ इति भवति कुत्रचित् आषाढ इतोपि अग्रेपि अहं कुत्रचित् दृष्टवान् एवमेवम् उच्चारणे भेदः अस्ति इति पुस्तके अस्ति कुत्रचित् अहम् इतोपि नक्षत्रवाचकशब्दस्य विषयान् दृष्टवान् एनिवे तत्र यदस्ति एकैकप्रदेशभेदः तदनुसारं कुत्रचिदेवं किं वदामः स्वरभेदः तु भवति कुत्रचित् ह्रस्वः भवति कुत्रचित् दीर्घः भवति चिन्ता नास्ति भवतः अत्र यदस्ति तथैव कुर्मः फल्गुनि अषाढाभ्यां टा अनौ वक्तव्यौ इति अस्ति टा अनौ फल्गुनी शब्दात् ट इति प्रत्ययः अषाढ शब्दात् अन् इति प्रत्ययः अपि भवति कस्मिन् अर्थे तत्र जातः इत्यर्थे तर्हि वार्तिकस्य अर्थं पश्यतु अत्र अस्ति अहं दर्शयामि किमस्ति फल्गुन्योः जात इत्य एकनिमेषः फल्गुनी आषाढ इत्याभ्यां क्रमात् तः अन् च स्त्रीत्वविशिष्टजातार्थे वक्तव्यम् इत्यर्थः यत्र स्त्रीत्वविशिष्टं भवति अर्थात् तस्मिन् नक्षत्रे जाता इत्यर्थे तस्मिन् नक्षत्रे जाता इत्यर्थे अर्थात् स्त्रीलिङ्गशब्दः यत्र भवति स्त्रीवाचकत्वं भवति तत्र फल्गुनी नक्षत्रे जाता आषाढ नक्षत्रे जाता इति यत्र तादृश विवक्षा भवति तादृशविवक्षायां किं भवति तत्र तस्मात् एक प्रथमशब्दः फल्गुनी शब्दात् टप् प्रत्ययः भवति अनन्तरं आषाढ शब्दात् किं भवति अन् प्रत्ययः भवति इत्यर्थः अन् प्रत्ययः भवति इत्यर्थः तर्हि तस्यापि एवं प्रक्रियां वयं पश्यामः फल्गुन्योः जाता फल्गुनी इति नक्षत्रद्वन्द्ववाचि एतादृशविषयेषु किमस्ति तत्र एवं कुत्रचित् भिन्न मतानि सन्ति नक्षत्राणां परन्तु अत्र तु फल्गुन्योः इति द्वन्द्वमस्ति नक्षत्रद्वन्द्वमस्ति फल्गुनी तेन फल्गुन्योः इति सप्तमी द्विवचनं फल्गुन्योः इति सप्तमी द्विवचनं फल्गुन्योः जाता अर्थात् फल्गुनी नक्षत्रयोः जाता काचित् इत्यर्थे फल्गुन्योः जाता इत्यर्थे पूर्वोक्त अण् प्रत्ययस्य अपवादः एषः नक्षत्रादि अण् अस्ति खलु सन्धिवेलादि ऋतु नक्षत्रेभ्यो अण् इति अण् प्रत्ययस्य तदेव नक्षत्राणः अपवादः नक्षत्र अणः अपवादः भवन्तः बालमनोरमया सह गच्छतु बालमनोरमां पश्यतु नक्षत्राणो अपवादः तत्र पुनः फल्गुनी शब्दात् तत्र जाता इत्यर्थे टप् प्रत्यये टकारस्य लोपः भवति अकारः न किं भवति टप् प्रत्ययस्य किं भवति असत्यम् एकनिमिषम् किं रूपमस्ति तत्र
फल्गुनी फल्गुनी टित् अस्ति खलु टुटु टित् अस्ति न सत्यं तर्हि किं भवति पश्यतु फल्गुनी इति भवति यस्य इति च इति इकारलोपः अनन्तरं जातार्थस्त्रीत्वे टित्वाद् ङीप् प्रत्ययः भवति टिट्ठाणञ् इति सूत्रेण ङीप् प्रत्ययः भवति तत्र पश्यतु एकवारं प्रक्रियां पुनः पश्यामः फल्गुनी इति शब्दः फल्गुनी शब्दात् ट इति प्रत्ययः टकारः इत् भवति चुटु तर्हि पुनः अकारः अवशिष्यते फल्गुनी आ इति स्थिते पुनः किं भवति फल्गुनी आ इति स्थिते यस्य इति च इति सूत्रेण फल्गुनी इत्यस्य ईकारस्य लोपः तर्हि फल्गुन इति जातं तावत्पर्यन्तं प्रातिपदिकम् अभवत् पुनः स्त्रीत्वविवक्षा अस्ति खलु फल्गुनी नक्षत्रे जाता इति स्त्रीत्वविवक्षायां किं भवति टिट्ठाणञ् द्वयसज् दग्नच् मात्रच् इति सूत्रेण तत्र स्त्रीप्रत्ययविधायकसूत्रेण तत्र ङीप् प्रत्ययः भवति ङीप् प्रत्ययः भवति चेत् तत्र किं भवति पुनः फल्गुनी इति रूपं भवति फल्गुनी इति पुनरपि फल्गुनी इत्येव भवति अषाढासु जाता इति अस्ति अषाढासु जाता अषाढ इति समूहवाचि नक्षत्रसमूहः अस्ति तर्हि तेन कारणेन तत्र सप्तमी बहुवचनम् अषाढासु जाता इति किमर्थं सप्तमी बहुवचनम् इत्युक्ते तत्र नक्षत्राणां बहुत्वविवक्षा अस्ति अर्थात् बहुवचनमस्ति तत्र अषाढासु जाता इत्यत्र अत्र किं भवति अन् प्रत्ययः भवति नक्षत्राणो अपवादः नक्षत्राणः अपवादः यद् नक्षत्राणः अपवादः इति अस्ति तत्र अन् इति भवति चेत् नकारस्य लोपः अषाढा अ इति भवति अषाढा अ इति स्थिते तत्र किं भवति यस्य इति च इति अकारलोपः अषाढ अषाढ इति भवति अषाढ तत्र जाता इति अषाढासु जाता इति स्त्रीत्वविवक्षायाम् अषाढासु जाता इति स्त्रीत्वविवक्षायां किं भवति स्त्रीत्वे टाप् प्रत्ययः अजाद्यदष्टाप् तर्हि अषाढ शब्दात् टाप् प्रत्ययः पुनः टकारपकारयोः लोपः अषाढ आ यस्य इति च इति अकारलोपे अषाढा इति रूपं भवति अग्रिमं सूत्रं टेक्स्ट् मध्ये गच्छामः वयम् इदानीं पुनः किमस्ति इतोपि एकं वार्तिकमस्ति इति मन्ये आषाढाभ्यां टाणोत्तरं स्त्रियामित्येव फल्गुनी आषाढ श्रविष्ठ आषाढाभ्यां छन् वक्तव्यः इति एकं वार्तिकं पुनः श्रविष्ठा नक्षत्रं श्रविष्ठा पुनः अत्र किमस्ति अत्र श्रविष्ठा इति अस्ति अत्र आषाढ अस्ति पश्यतु तर्हि अहं न जानामि आषाढ इति भिन्ननक्षत्रं स्यात् आषाढ इति भिन्नं वा इति एकवारं श्रविष्ठ आषाढाभ्यां छन् वक्तव्यः इति अस्ति श्रविष्ठ आषाढाभ्यां छन् वक्तव्यः इति तत्र श्रविष्ठा नक्षत्र जाता इत्यर्थे आषाढे जाता इत्यर्थे छन् इति प्रत्ययः वक्तव्यः इति अस्त्रियामपि अत्र स्त्रियाम् इति नियमः नास्ति पुल्लिङ्गे अपि भवति कारणम् अत्र पुरुषः अपि भवितुमर्हति श्राविष्ठीयः इति भवति आषाढीयः भवति तत्र छन् इति भवति चेत् नकारस्य संज्ञालोपः प्रक्रियां पश्यामः प्रथमं तु वार्तिकस्य अर्थः तु किमस्ति तत्र किमपि दत्तं नास्ति तथा एकवारं पश्यामः अत्र छन् वक्तव्यः इति अस्ति नक्षत्राणो अपवादः